अथ शिवमहिम्न स्तोत्रम् पुष्पदन्त उवाच महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाचः सर्वस्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतपन्थानन्तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायञ्चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीता वाच परमममृतम् निर्मितवतस्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेताम् वाणीम् गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यम् यत्तज्जगदुदय रक्षा प्रलयकृत त्रयी वस्तु व्यस्तम् तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणिम् विहन्तुम् व्याक्रोशीम् विदधतैहैके जडधियः किमीह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यो नवसरदुःस्थो हतधियः कुतर्कोऽयम् कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयववन्तोऽपि जगता मधिष्ठातारम् किम् भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वाम् प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यम् योगः पशुपतिमतम् वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमरपथ्यमिति च रुचीनाम् वैचित्र्यादृजुकुटिलनानापथजुषाम् नृणामेको गम्यस्त्वमसि पयसामर्णवैव महोक्षखट्वाङ्गम् परशुरजिनम् भस्मफणिनः कपालम् चेतीयत्तव वरदतन्त्रोपकरणम् सुरास्तान्तामृद्धिम् दधति तु भवद्भूप्रणिहिताम् न हि स्वात्मा रामम् विषयमृगतृष्णा भ्रमयति ध्रुवम् कश्चित् सर्वम् सकलमपरस्त्वद्ध्रुवमिदम् परो ध्रव्याध्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मितैव स्तुवन् जिह्रेमि त्वाम् न खलु ननु धृष्टा मुखरता तवैश्वर्यम् यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेतुम् यातावनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्याम् गिरिशयत् स्वयम् तस्थेताभ्याम् तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून भृतरणकण्डूपरवशान् शिरः पदमश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वत्सेवासमधिगतसारम् भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्यापातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीद्ध्रुवमुपचितो मुह्यति खलः यदृद्धिम् सुत्राम्णो वरद परमोच्चैरपि सति मधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रम् तस्मिन् वरिवसि तरी त्वच्चरणयोर्न कस्या उन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्य स्त्रीनयन विषम् संहृतवतः सकल्माशः कण्ठे तव न कुरुते न श्रियमहो
विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सुरदेवासुरनरे निवर्तन्ते नित्यम् जगति जैनो यस्य विशिखाः स पश्यन्नीशत्वामितरसुरसाधारणमभूत् स्मरस्मरतव्यात्मा न हि व शिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदम् विष्णोर्भ्राम्यद्भुज परिहरुग्णग्रहगणम् मुहूर्द्यौर्दौ स्थैयात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वम् नटसि ननु वामैव विभूता वियद्व्यापीतारागणगुणितभेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारम् जलधिवलयन्तेन कृतमी त्यनेनैवोन्नेयम् धृतमहिमदिव्यम् तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयम् त्रिपुरतृणमाडम्बरविधेर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुधियः हरिस्ते साहस्रम् कमलबलिमाधाय पदयोर्यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणाम् रक्षायै त्रिपुरहर जागरति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमताम् क्व कर्म प्रध्वस्तम् फलति पुरुषाराधनमृते अतस्त्वाम् सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धाम् वद्वा कृतपरिकरः कर्मसु जनः क्रियादक्षो दक्षक्रतुपतिरधीशस्तनुभृताम् मृषीणामार्त्विज्यम् शरणदसदस्यासुरगणाः क्रतुभेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवम् कर्तु श्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथन्नाथ प्रसवमभिकम् स्वाम् दुहितरम् गतम् रोहितभूताम्रिरमैषु मृष्यस्य वपुषा धनुष्पाणेर्यातम् दिवमपि सपत्राकृतममुम् त्रसन्तन्तेद्यापीत्यजति न मृगव्याधरभसः स्वलावण्या शंसा धृतधनुषमह्नाय तृणवत् पुरप्लुष्टम् दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणम् देवीयमनिरतदेहार्धघटना दवैति त्वामद्भावत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचरा चिताभस्मालेपस्रगपि नृकरोटी परिकरः अमङ्गल्यम् शीलम् तव भवतु नामैवमखिलम् तथापि स्मर्तॄणाम् वरद परमम् मङ्गलमसि मनः प्रत्यक्चित्ते सविदमवधायात्तमरुतः प्ररेशद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदाल्लुक्याह्लादम् हृदैव निमज्जामृतमये दधत्यन्तस्तत्त्वम् किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वम् सोमस्त्वमसि पवनस्त्वम् हुतवः त्वमापस्त्वम् योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवम् त्वयि परिणता बिभ्रतु गिरम् न विद्मस्तत्तत्त्वम् वयमिह तु यत्त्वन्न भवसि त्रयीम् तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तम् व्यस्तम् त्वाम् शरणदगृणात्योमिति पदम् भवः शरवो रुद्रः पशुपतिरथोग्रः सह महाम् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकम् प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमक्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो
नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यम् क्वचेदम् क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य माम् भक्तिराधात् वरद चरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमम् स्यात् कज्जलम् सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानामीशपारन्न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहरहर नवद्यम् धुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वम् गुरोः परम् दीक्षादानम् तपस्तीर्थम् ज्ञानम् यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलाम् नार्हन्ति षोडशीम् कुसुमदशन नामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स गुरुनिजमहिम्नो भ्रष्ट एवास्य दोषात् स्तवनमिदमकार्षीत् दिव्यदिव्यम् महिम्नः सुरवरमुनिपूज्यम् स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपम् किन्नरैस्तूयमानः स्तवनमिदममोघम् पुष्पदन्तप्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयताम् मे सदा शिवः इति श्रीपुष्पदन्तविरचितम् शिवमहिम्न स्तोत्रम् समाप्तम्। ॐ स्वस्ति।